श्री शिवमहिम्न स्तोत्र श्री गणेशाय नमः. श्री पुष्पदन्तुवाच महिम्नः पारन्ते परमविदिशो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः. अथ वाच्यः सर्व स्वमतिपरिणामावधिगृणन् ममाप्येष्य स्तोत्रे हरनिरपवादः परिकरः. अतिथः पन्थानं तव च महिमा वाङ्मनसयो अतद्वयावृत्त्या यं चकितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषय पदे त्वर्वाचीने पतितनमनः कस्य न वचः. मधुस्फीता वाचः परममृतनिर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोरविस्मयपदं मम त्वेतान् वाणीं गुणकथनपुण्येन भवतः पुनामित्यर्थेऽस्मिन् पुरमथनबुद्धिरव्यवसिता. तवैश्वर्यं यत्तत् जगदुदयरक्षा प्रलयकृत् त्रयीवस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयां रमणीं विहन्तुं व्याक्रोशिं विदधत इहेके जडधिय. किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्केश्वर्ये त्वयन्नवसरदुःस्थो हतधिय कुतर्कोऽयं कांश्चित् मुखरयति मोहाय जगतः. अजन्मानो लोकः किमवयवन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिर्नादृत्य भवति अनीशो वा कुर्यात् भुवनजनने कः परिकरो यतो मन्दास्त्रवां प्रत्यमरवर संशरेत इमे. त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमधः पथ्यमिति च रुचीनां वैचित्र्या दृजुकुटिलनानापतजुषान् नृणामेकोकम्यस्त्रवमसि पयसामर्णव इव. मोक्षः खट्वाङ्गं परशुरजिनं भस्मफनिनः कपालं चेति यत्तौ वरदतन्त्रोपकरणं सुरास्तान्तामृद्धिं ददति तु भवदभूं प्रणिहितां न हि स्वात्वा रामं विषयमृगतृष्णा भ्रमयति कश्चित् सर्वं सकलमपरस्त्रव ध्रुवमिदं परो ध्रुव्याध्रुवे जगति गदति व्यस्तविषये समस्तेऽपि तस्मिन् पुरमथनतैर्विस्मित इव स्तुवन्दिर्रेमि त्वान्न खलु ननु दृष्टा मुखरता. तवैश्वर्यं यत्नात् यदुपरि विरंशिरहरिरध परिच्छेत्तुं याता वनिलमनलस्कन्धवपुष ततो भक्तिश्रद्धा भरगुरुगृणदभ्यां गिरिशयत् स्वयं तस्ते ताभ्यां तव किमुनुवृत्तिर्न फलति. अयत्नादासाध्य त्रिभुवनं वैरव्यतिकरं दशास्यो यद्बाहुन् भृतरन् कण्डूपरवशान् शिरः पद्मश्रेणी रचितचरणम्भोरुहबले स्थिरायास्त्रवद्भक्ते श्रीपुरहरविस्फुरजितमिदम् अमुष्यवत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वयासि ध्रुवमुपचितो मुह्यति खलः. यद्रुद्धिं सुत्राम्नो वरदपर्मोच्चैरपि सतिम् अधश्चक्रे बाणः परिजनविधेयत्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरित्वच्चरणयोः न कस्याप्युनन्ते भवति शिरसस्त्रवयौवनतिः. अकाण्ड ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीत् यस्त्रिनयन विषं संहृतवतः सकल्माशः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः. असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं
जगति जैनो यस्य विशिखाः सपश्यन्निशत्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वशिषु पथ्यपरिभवः महीपादाघातत् प्रजति सहसा संशयपदं पदं विष्णुर्भ्राम्यत् भुजपरिगरुग्णग्रहगणं मुहुर्द्योर्द्योस्थ्यं यात्यनिवृत्तजटा ताडिततटा जगद्रक्षाये त्वन्नटसि ननु वामेव विभुता यद्व्यापी तारा गणगुणितफेनोद्गमरुचिः प्रवाहो वाराह्यः प्रसुतलुद्रष्टशिरसि ते जगत्पीपाकारं जलधिवलयन् तेन कृतमिति अनेनैवोनेयन् द्रुतमहिमदिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्को रथचरणपाणिश्चर इति दिदक्षोस्ते कोयन् त्रिपुरतृणमाडम्बरविधिः विधेये क्रीडन्त्यो न खलु परतन्त्रः प्रबुधियः हरिस्ते साहस्रन् कमलबलिमाधाय पदयोः यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुष त्रयाणां त्रक्षायै त्रिपुरहर जागर्ति जगतां क्रतौ सुप्ते जागृत्वमसि फलयोगे क्रतुमतां वक्कर्म प्रध्वस्त्वं फलति पुरुषाराधानमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः क्रतुपतिरधिशस्तनुभृतां ऋषीणामार्तिवच्चो शरणदसदस्याः सुरगणाः क्रतुभ्रंशस्त्रवत्तः क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुं श्रद्धा विधुरमभिचाराय हि मखाः प्रजानाथन्नाथ प्रसभमभिकं स्वान्दुहितरं गतं ब्रोहिद्भूतां रिरमयुषु मृषस्य वपुषा धनुष्पाणिर्यातन् दिवमपि सपत्रा कृतममुं त्रसन्तं ते त्यापि त्यजति न मृगव्याधरभसः स्वलावण्याशंसा धृतधनुषमन्नाय तृणवत् पुरप्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैनन्देवी यमनिरतदेहार्धघटनात् अवैति त्वामद्धा बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचाः सहचराः चिताभस्मः लेपः स्रगपि नृकक्रोटिपरिकरः अमङ्गल्यं शीलं तव भवतु नामेवमखिलं तथापि स्मर्तनां वरद परमं मङ्गलमसि मनः प्रत्यक्कचित्ते सविदमविधायात्तमरुतः प्रहिष्यद्रो मानः प्रमदसलिलोत्सङ्गतिदृशः यदा लोक्याह्लादं हृद इव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिंस्तत् किल भवान् त्वमर्कस्त्रवं सोमस्त्रवमसि पवनस्त्रवं हुतवः त्वमापस्त्रवं व्योम त्वमु धरणिरात्मा त्वमिति च परिच्छिन्ननामेवन् त्वयि परिणता बिभ्रति गिरं न विदामस्तत्तत्त्वं वयमिह तु यत्त्वन्न भवसि त्रयीन्तिस्त्रो वृत्ति स्त्रिभुवनमथो तृणपि सुरान् अकाराद्दैर्वर्णे स्त्रिभिरभिदधत तीर्णविकृति तुरीयन्ते धाम ध्वनिभिरवरुन्धानमनुभिः समस्तव्यस्तन्त्वान् शरणदग्रणात्योमिति पदम् भवः शर्वो रुद्र पशुपतिरथोग्रः सह महान् तथा भीमेशानाविति यदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मे धाम्ने प्रणिहितनमस्योऽस्मि भवते नमो नेदिष्ठाय
प्रियदवदविष्ठाय च नमः नमः क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै तै तदिदमतिसर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपर्णति चेतः क्लेशवशं क्वचेदं क्वच तव गुणसिंहोल्लङ्घिनी शश्वद्रद्धि इतचकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् आशितगिरिसमं स्यात् कञ्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारन्न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेः कृतितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधानः रुचिरमलघुवृत्तैः स्तोत्रमेतच्चकार अहरहरणवद्यं ध्रुजटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमानयः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्नः परो देवो महिम्नो नापरा स्तुतिः अघोरान्नः परो मन्त्रो नास्ति तत्त्वं गुरोः परं दीक्षादानं तपस्तीर्थं ज्ञानं यागादिका क्रियाः महिम्नस्तव पाठस्य कलान्नार्हन्ति षोडशीं कुसुमदशननामा सर्वगन्धर्वराज शशिधरवरमौलेर्देवदेवस्य दास स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदकार्षित् दिव्यं महिम्नः सुरगुरुमभिपूज्य स्वर्गमोक्षेकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरः स्तूयमान स्तवनमिदममोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारी सर्वमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रियतां मे सदाशिवः तव तत्त्वन्न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेश इति श्रीपुष्पदन्तविरचितं शिवमहिम्नस्तोत्रं सम्पूर्णं श्रीसाम्ब शिवार्पणमस्तु।